नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। केरळराज्ये पोन्नानीदेशे नूतन नवनिर्माणकेन्द्रम् आगामिनि ऑगस्ट मासात् प्रभृति कर्मसज्जं भविष्यतीति अधिकृताः निवेदयन्ति। पोन्नानी नवनिर्माणकेन्द्रात् निर्मिता प्रथममहानौः आगामिनि वर्षे डिसेम्बर् मासात् बहिर्गमिष्यति। पोन्नानी नौनिस्थानकेन्द्रे 39 एकर् भूमिः हैदराबाद आस्थान नवनिर्माणसङ्घः नवनिर्माणार्थं केरळसर्वकारेण सह हस्ताक्षरं कृतवान् अस्ति। वर्तमानकाले 200 कोटि रूप्यकाणि व्ययीकृत्य एव द्वौ आग्निकटप् नौकयोः निर्माणार्थम् आदेशः लब्धः इति निर्माणसङ्घः न्यवेदयत्। अस्य प्रथम आदेशश्च सिङ्गपूर् राष्ट्रादेव आगतः अस्ति। प्रतिहोरं 200-400 किलोवाट् शेषियुक्त बेटरीद्वारा वर्तमाने महानौके एव निर्मितः स्तः। समुद्रतीर मत्स्यबन्धनपद्धत्यर्थं सहायकराणि यानानि अपि भाविनि निर्मास्यति इति च नवनिर्माणसङ्घः प्रस्तौत्। व्याज पेन्शन् संख्या स्वनाम्नि अनधिकृतरीत्या सम्पादिता इति व्यवहारे आरोपणविधेयान् विरुद्ध्य व्यवहारं कर्तुं न्यायालयम् उपगम्य भूतपूर्व स्वास्थ्यमन्त्री श्रीमती पी.के. श्रीमती महोदया कण्णूर् सैबर् रक्षिपुरुषसङ्घैः अस्याः आवेदनं रेखाङ्कितमस्ति। कुन्नङ्कुलं मण्डलपूर्वविधानसभा सामाजिकस्य पी.के. कृष्णस्य जाया इति नाम्नि पी.के. श्रीमती परिवार पेन्शन् संख्या अन्यायरीत्या सम्पादिता इति वार्ता सामूहिकमाध्यमद्वारा जनं टीवी, कर्मा न्यूस्, सुप्रभातं दिनपत्रं च वार्ताः निर्गमिताः आसन्। स्वस्याः निरपराधित्वं स्थापयितुम् ईदृश आधाररहितां वार्तां कृतानां च विरुद्ध्य एव व्यवहारं कर्तुं सा निश्चिताय च। अस्मिन् विषये राज्यमुख्यमन्त्रिणः गृहमन्त्रिणश्च प्रत्येकं कृते साहाय्ये सा स्वस्याः धन्यवादं प्राकटयत् च। धन्यवादः।